हरिः ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 22तमं दिनम्। अत्र एकवारं गतकक्षायाः पुनर्स्मरणं। तत्र एचो यवायावः पुनः तत्र यथासङ्ख्यम् अनुदैशः समानाम् अनयोः सूत्रयोः अध्ययनं वयं कृतवन्तः। तद्वतेव तत्र कथं यथासङ्ख्यं इको एचि इत्यत्र प्रवर्तते इत्यपि वयं दृष्टवन्तः। एकवारं स्थूलतया एकवारं पुनस्मरणं करिष्यामः। तत्र एचो यवायावः इत्यत्र एच् इत्यत्र चत्वारः वर्णाः ए ओ ऐ औ इत्येवं, पुनः तत्र अयवायावः इति तत्र आदेशाः भवन्ति। ऐ औ आय् औ एवम् एते चत्वारः अवयवाः तत्र आदेशाः भवन्ति। परन्तु कस्य स्थाने कः आदेशः भवति इति ज्ञातुं तत्र एकां परिभाषां वयं पठितवन्तः। तद् यथासङ्ख्यम् अनुदेशः समानाम्। अत्र आदेशः यथासङ्ख्यं भवति, यतः उभयत्र अपि गणसङ्ख्या समाना अस्ति। एच् इत्यत्रापि ए ओ ऐ औ इत्यत्र चत्वारः अवयवाः, पुनः अयवायावः इत्यत्रापि चत्वारः अवयवाः। अतः प्रथमस्य प्रथमः आदेशः, द्वितीयस्य द्वितीयः आदेशः, एवं क्रमशः यथासङ्ख्यम् आदेशाः भवन्ति इति ज्ञातवन्तः। अतः अत्र उदाहरणानि हरे ए इत्यत्र चतुर्थी विभक्ति प्रक्रियायां हरे प्लस् ए इत्यत्र एकारस्य अयादेशः भवति, पुनः हरये इति रूपं, पुनः विष्णु ए इत्यत्रापि अवादेशः, ओकारस्य अवादेशे कृते विष्णवे इति रूपं, पुनः नै अक इत्यत्र ऐकारस्य आयादेशे कृते नायक इति रूपं, पुनः पौ अक इत्यत्रापि औकारस्य आवादेशे कृते पावक इति रूपं। तद्वयं ज्ञातवन्तः। पुनः तत्र अन्यानि उदाहरणानि दृष्टवन्तः। कठे उपविशति, कठ्य उपविशति, कठे उपविशति, पुनः गुरो इति गुरविति, पुनः तस्मै एतत्, तस्मा एतत्, बालकौ आगतौ, बालकावागतौ, एवम् उदाहरणानि दृष्टवन्तः। पुनः तत्र यथासङ्ख्यम् इत्यत्र उभयोः गणयोः सङ्ख्या यदा समाना भवति तदानीं यथासङ्ख्यम् इत्यनेन तत्र परिष्कारः, अत्र कः आदेशः भवितुम् अर्हति इति ज्ञातुं शक्नुमः। तद्वतेव अत्रापि इको एच् इत्यत्रापि इक् इत्यत्र चत्वारः अवयवाः सन्ति, ऊरुलु, पुनः एण् इत्यत्रापि यवरल एवं चत्वारः अवयवाः सन्ति। अत्रापि यथासङ्ख्यं भवितुम् अर्हति वा इति चेत् आम्, अत्रापि भवितुम् अर्हति। अतः इको एच् इत्यत्र उभयता तत्र आदेशपरिष्कारः क्रियते। स्थानेऽन्तरतमः इत्यनेन स्थानतुल्यत्वेन आदेशः भवितुम् अर्हति। यथासङ्ख्यम् इत्येवमपि स्वीकर्तुं शक्नुमः। अत्र जातिपक्षः, व्यक्तिपक्षः इत्येवं वयं दृष्टवन्तः, परन्तु इदानीं तद् नावश्यकम्। अतः उभयथा अपि तत्र आदेशः निर्णीयते इति वयम् अवगच्छामः इदानीम्। अस्तु, एवं गतकक्षायां वयं दृष्टवन्तः। इदानीम् अग्रिमं सूत्रमेकं पश्यामः। लोपशाकल्यस्य अथवा लोपः शाकल्यस्य एवम् एकं सूत्रं वर्तते। एतत् सूत्रम् अष्टमाध्यायस्य तृतीयपादस्य 19 सूत्रं वर्तते। अत्र पदद्वयं लोपः शाकल्यस्य एवं पदद्वयं। तत्र लोपः इति प्रथमा एकवचनं, शाकल्यस्य इति षष्ठी एकवचनं, पुनः अनुवृत्तिः अत्र सूत्रद्वयं तत्र अनुवर्तते। तत्र भो भगो अगो अपूर्वस्य योषि, पुनः व्यो लघुप्रयत्नतरः शाकटायनस्य एवं सूत्रद्वयं तत्र अनुवर्तते।
पुनः तत्र अपूर्वस्य इति पदं तत्र अनुवर्तते, पुनः अशी इति पदम् अनुवर्तते, अत्र व्योः इत्यपि पदं तत्र अनुवर्तते। अत्र व्योः लघुप्रयत्नतरः इत्येव सूत्रं, तत्र व्योः इत्यत्र विसर्गस्य रेफादेशः कृतः वर्तते, अतः व्योरिति न व्योः। अतः व्योः अपूर्वस्य अशी लोपः शाकल्यस्य, एवं सम्पूर्णसूत्रं भवति, पञ्चपदात्मकं सूत्रं। पुनः तत्र अधिकारत्रयं तत्र प्रवर्तते। पदस्य इति एकम् अधिकारः, पुनः पूर्वत्रासिद्धम् इति एकः अधिकारः, संहितायाम् इति एकः अधिकारः, एवम् अधिकारत्रयं तत्र प्रवर्तते। अतः पूर्णं सूत्रं पदस्य अपूर्वयोः व्योः अशी शाकल्यस्य लोपः, एवं पूर्णं सूत्रं भवति। परन्तु इदानीं क्रमशः पश्यामः। इदानीं लोपः शाकल्यस्य इत्यत्र एतत् सूत्रं तु विधिसूत्रं भवति। अनेन किम् अत्र बोध्यते, नो चेत् किं विधीयते इति चेत् तत्र लोपकार्यं विधीयते इति ज्ञातव्यम्। अत्र लोपः भवति इति सूत्रस्य अर्थः। कदा लोपः भवति तद्वयं पश्यामः। अत्र पश्यन्तु, लोपः अपूर्वस्य व्योः अशि लोपः, अतः व्योः लोपः भवति, व्योः लोपः भवति। अत्र व्योः इत्यस्य कः अर्थः? अत्र वकारः यकारः, अत्र वर्णद्वयस्य इति अर्थः, वकारस्य तथा यकारस्य। अत्र इतरेतर द्वन्द्वे व्योः इति रूपं भवति, व्योः लोपः। अत्र वकारस्य यकारस्य लोपः भवति इति अस्य सूत्रस्य एतावत् पर्यन्तम् अर्थः ज्ञातः। पुनः तत्र अपूर्वस्य कीदृशः व्योः इति चेत् अपूर्वयोः, नो चेत् आवर्णः यस्मात् वकारात् वा यकारात् वा पूर्वः भवति, तादृश वकार यकारयोः लोपः। इत्युक्ते आवर्णः प्लस् वकारः यकारः भवति चेत् तत्र वकारस्य यकारस्य च लोपः भवति। अत्र उपस्थितिः एकदा नैव भवति, अतः वकारः भवेत्, नो चेत् यकारः भवेत्। अतः द्वयोः अपि लोपः एकदा न भवति, एकत्र वकारः भवेत्, अन्यत्र यकारः भवति, तथा स्वीकरणीयम्। अतः अपूर्वस्य वकारस्य लोपः भवति, तथैव अपूर्वस्य यकारस्य लोपः भवति इति तत्र अर्थः। पुनः तत्र इतोपि एकं निमित्तं वर्तते, अशि परे। अश्वर्णात् परे विद्यमानस्य अपूर्वस्य वकारस्य अशि परे विद्यमानस्य अपूर्वस्य यकारस्य लोपः भवति इति अर्थः। अत्र पुनः अपूर्व इत्यनेन आवर्णात् परम् इत्युक्ते आवर्णः पूर्वः यस्य सः इति अपूर्वस्य यस्य तस्य इति। तत्र आवर्णः इत्यनेन ह्रस्व आकारः अपि भवेत्, तथा दीर्घ आकारः अपि तत्र स्वीकार्यः। अतः अपूर्वः इत्यनेन ह्रस्वः अपि आकारः गृह्यते, दीर्घः अपि आकारः गृह्यते। अतः यत्र यत्र वकारः वा यकारः वा तयोः पूर्वम् अकारः आकारः तथा तयोः परम् अश्वर्णः यत्र यत्र भवति तत्र वकारस्य यकारस्य च लोपः भवति इति अस्य सूत्रस्य अर्थः। अत्र पश्यन्तु, एकवारं पूर्णं लिखामः चेत् एतादृशं भवति। अकारः वा आकारः वा प्लस् यकारः वा वकारः वा प्लस् अश्वर्णः। अत्र अश्वर्णः इत्यत्र
अश् इति प्रत्याहारः अत्र सर्वे स्वराः गृह्यन्ते तथा अन्तस्थाः अपि हायवरल अन्तस्थाः हा एते अपि गृह्यन्ते पुनः मृदुव्यञ्जनानि अपि गृह्यन्ते अतः यत्र यत्र एतादृश संभवः भवति तत्र यकारस्य वकारस्य च लोपः भवति इति ज्ञातव्यम् पुनः अत्र अधिकारं पश्यामश्चेत् पदस्य इति अधिकारः अत्र प्रवर्तते अतः कः विषयः अत्र ज्ञायते इति चेत् पदान्ते विद्यमानस्यैव वकारस्य अथवा यकारस्य लोपः भवति अन्यत्र न अथवा अतः so I have shown it in dotted lines यत्र यत्र यकारः वकारः पदान्ते भवति तत्र एव लोपः भवति यदि तस्मात् यकारात् वकारात् वा पूर्वम् अकारः वा आकारः वा भवेत् तथैव तस्मात् परम् अश्वर्णः यत्र भवति तत्रैव लोपः भवति so there are three conditions I guess what is the purvanimittam paranimittam tarhi padante evam there are three conditions if three conditions satisfied then the yakarasya vakarasya cha lopah bhavati iti arthah अस्ति इदानीं अत्र इतोपि एकं पदं वर्तते अत्र पूर्वत्र सिद्धं वयम् अग्रे पश्यामः संहितायाम् इति जानीमः यत्र यत्र यकार वकार तथा अश्वर्णयोः मध्ये संहिता भवति तत्र एव अस्य सूत्रस्य प्रसक्तिः this sutra can happen only when the yakara or vakara with is very closely placed with ashvarna so तदानीमेव अस्य सूत्रस्य प्रसक्तिः अतः संहितायाम् इति अधिकारः पदस्य इत्यनेन पदान्ते विद्यमानस्य यकारस्य वकारस्य एव लोपः भवति इति ज्ञायते पूर्वोत्तर सिद्धं वयम् अग्रे पश्यामः तद्वत् एव अग्रे लोपः शाकल्यस्य अत्र शाकल्यस्य कः अर्थः अत्र शाकल्यः इति वैयाकरणस्य नाम एतत् अनेन किं ज्ञायते अस्य वैयाकरणस्य मते यकारस्य वकारस्य च लोपः भवति इति अर्थः अवगम्यते इति मन्ये तो लोपः शाकल्यस्य मतेन अत्र लोपः भवति इति उच्यते तेन किं ज्ञायते शाकल्यस्य मतेन लोपः परन्तु अन्येषां वैयाकरणानां मतेन तत्र लोपः न भवति इत्युक्ते पाणिनीयमते वा नो चेत् अन्यस्य वैयाकरणस्य मते वा तत्र लोपः न भवति इत्येव तत्र अर्थः तेन किं ज्ञायते अयं नियमः वैकल्पिकः नियमः यतः भाषायां कुत्रचित् यकारस्य वकारस्य लोपः दृश्यते कुत्रचित् न दृश्यते परन्तु शाकल्यस्य मतेन अवश्यं भवति इति शाकल्याः वदति परन्तु अन्यवैयाकरणाः न भवति भवितुम् अर्हन्ति इति एवं स्वीकुर्वन्ति अतः अयं नियमः वैकल्पिकः इति ज्ञातव्यम् अतः एतदेकम् उदाहरणं यत्र यत्र सूत्रे कस्यचित् वैयाकरणस्य नाम भवति तेन सूत्रेण विधीयमानं कार्यं वैकल्पिकं भवति so wherever you see some name of the grammarian noted or given by Panini that particular karyam is optional because that particular karyam happens in the mata in the opinion of that particular grammarian but it is not for other grammarians so in that way it is taken as vaikalpikam so there are many things to understand here so hope you are able to get it अतः यकारवकारस्य च लोपः विकल्पेन भवति यदा यकारः वा वकारः वा पदान्ते भवेत् तथा तस्मात् पूर्वम् अवर्णः वा आवर्णः वा इत्युक्ते अकारः वा आकारः वा भवेत् तस्मात् परम् अश्वर्णः भवेत् पुनः
अश्वर्णे यकारवकारे अश्वर्णयोः मध्ये संहिता भवेत्. यत्र तादृशं भवति तत्र लोपः विकल्पेन भवति शाकल्यमतेन. एवं स्वीकरणीयम्. इदानीम् एकम् उदाहरणं पश्यामः. इदानीं एचो यवा यावः इत्यस्मिन् सूत्रप्रसङ्गे तत्र यान्तावान्तादिशन् सन्धिं वयं पठन्तः स्मः. तत्र लोपशाकल्यस्य इत्यस्य किं प्रयोजनम्, अस्य सूत्रस्य पठनेन किं प्रयोजनम् इति चेत् तत्र यान्तावान्त आदेशे सन्धौ एव अस्य सूत्रस्य अपि प्रसक्तिः भवति. यथा इकोनिचि इत्यत्र अनचि च पुनः जलां जश् जषि इत्येतेषां सूत्राणां प्रसक्तिः आसीत्. तद्वदेव एचो यवा यावः इत्यत्र अपि लोपः शाकल्यस्य इत्यस्य अपि प्रसक्तिः अस्ति इति कारणेन अस्माकं पाठ्यक्रमे इदं सूत्रं स्वीकृतं वर्तते. अस्तु, इदानीं कथम् एतत् सूत्रं तत्र प्रवर्तते इति वयं पश्यामः. हरे इह इति पदं तत्र एकारस्य अयादेशः भवति. अतः आर इह इति रूपं भवति. आर् प्लस् ऐ प्लस् इ प्लस् ह, हर इह इति रूपं भवति. अत्र पश्यन्तु, हरे इति एकं पदम्, इह इति एकं पदम्. अस्तु, पदान्ते यकारः अस्ति. अतः एकारः पदान्ते एकारः अस्ति. तस्मिन् स्थाने ऐ इति आदेशः भवति. अतः ऐ आदेशे कृते तत्र एकारः पदान्ते वर्तते. तस्मात् एकारात् पूर्वम् अकारः वर्तते. पुनः तस्मात् एकारात् परम् अश्वर्णः इत्युक्ते स्वरः कश्चन वर्तते. So this is the scenario here. So यकारः अस्ति पदान्ते, यकारात् पूर्वम् अवर्णः अस्ति, यकारात् परम् इ इत्युक्ते अश्वर्णः अस्ति. अतः अस्य सूत्रस्य प्रसक्तिः भवितुम् अर्हति. ओके, इदानीम् अनेन सूत्रेण किं भवति, यकारस्य लोपः भवति. तेन अर् प्लस् आ प्लस् इ प्लस् ह इत्येवं स्थितिः तत्र भवति. पुनः तस्मात् परं हर इह इति रूपं भवति. अत्र चाट् मध्ये प्रश्नः आसीत्, पदस्य पुनः पूर्वोत्तरसिद्धम् उभयोः अपि समानसङ्ख्या भवति वा सूत्रसङ्ख्या इति चेत् तत्र नास्ति. पूर्वोत्तरसिद्धम् इति 8 to 1, that is right, and padasya is it is little before than this one. The sutra sankhya is wrong actually here. अस्तु, इदानीं प्रक्रियां पश्यामः. इदानीं यकारलोपे कृते, लोपः शाकल्यस्य इत्यनेन यकारलोपे कृते तत्र हर इह इति रूपसिद्धिः भवति. इदानीं पुनः पश्यन्तु, अर इत्यत्र अन्ते अकारः, इह इत्यत्र आरम्भे इकारः अस्ति. अकार इकारयोः पुनः गुणसन्धिः भवितुम् अर्हति. पुनः अर प्लस् ए प्लस् ह इति भवितुम् अर्हति. अत्र एकारादेशः भवति. अकार इकारयोः एकारादेशः. अत्र एतावत् पर्यन्तं वयं गुणसन्धिं न अधीतवन्तः, परन्तु वयं जानीमः अकार इकारयोजनेन तत्र गुणः एकारः तत्र भवितुम् अर्हति. अतः अरेह इति रूपसिद्धिः भवेत् इति वयं चिन्तयामः. परन्तु अत्र कः विशेषः इति चेत् तत्र अयं विषयः, अयं लोपशाकल्यस्य एतत् सूत्रं वैकल्पिकं सूत्रम् अस्ति इति कारणेन यदि यकारस्य लोपः भवति एतादृशी प्रक्रिया तत्र भवति. यदि यकारस्य लोपः न भवति तदानीं साक्षात् अरैः इत्येवं रूपं भवति. परन्तु अत्र पूर्वत्र पश्यामः अरैः इत्यत्र आ प्लस् इ इत्यनयोः योजनेन पुनः तत्र एकारे आदेशे कृते अरेः इति रूपसिद्धिः भवति. परन्तु वयं पूर्वं जानीमः यत्र यत्र एतादृश यकारः लोपः भवति ततः परम् अन्यः कोऽपि सन्धिः तत्र प्रवर्तितुं न शक्यते इति वयं पूर्वं पठितवन्तः.
इदानीं तादृशम् अत्र कथम् तर्हि अत्र रूपं किं भवितुम् अर्हति? अरैः इति एकं रूपम्, अरैः इति एकं रूपं, परन्तु अरेः इति रूपम् असाधु भवति, तद्वयं जानीमः। परन्तु तत्र शास्त्रे तत् कथं बोधितम् अस्ति, तत् कथं पाठितं वर्तते शास्त्रे इति चेत् तत्र एव अन्यः अधिकारः तत्र प्रवर्तते, पूर्वत्रासिद्धम् इति अधिकारः तत्र प्रवर्तते। तदेकवारं तद् अधिकारं दृष्ट्वा पुनः अत्र आगत्य तत्र कथम् अस्य निषेधः भवति इति वयं पश्यामः। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।